पीतं केशेरिपोरपि असृजिरधपदे संसृतेऽप्युत्कटाक्षम् चन्द्राधः कार्यन्त्रे वपुषि च दलने मण्डले च स्वराङ्कम् हस्ते वक्त्रे च हेतिस्तव गितमसमं लोचने मोचने च स्तादस्तोकाय धाम्ने सुरवरपरिषत्सेवितं दैवतं वः चित्राकारैः स्वचारैर्मितसकलजगज्जागरूकप्रतापः मन्त्रं तन्त्रानुरूपं मनसि कलयतो मानयन्नात्मगुह्यान् पञ्चाङ्गस्फूर्तिनिर्वर्तितरिपुविजयो धाम षण्णाङ्गुणानाम् लक्ष्मीराजासनस्थो वितरतु भवतां पूरुषश्चक्रवर्ती अक्षावृत्ताभ्रमाल्यान्यरविवरलुठच्चन्द्रचण्डद्युतीनि ज्वालाजालावलीढस्फुटदुडुपटली पाण्डुदिक्मण्डलानि चक्रान्ताक्रान्तचक्राचलजलितमहीचक्रवालार्तशेषाणि अस्त्रग्रामाग्रिमस्य प्रददतु भवतां प्रार्थितं प्रस्थितानि स्थूलं त्यक्तात्मशीलं शृणिरणुकघृणिः पट्टिसस्पष्टसादः शक्तिशालीनशक्तिः कुलिशमकुशलं कुण्ठधारः कुटहरः दण्डश्चण्डत्वशून्यो भवति तनुधनुर्यत्पुरस्तात्सवस्तात् ग्रस्ताशेषास्त्रगर्वो रथचरणपतिः कर्मणे शर्मणाय शृण्णाजानेयवृन्दं क्षुभितरथगणं सन्नसान्नाह्ययूधम् क्ष्वेलासंरम्भहेलाकलकलविगलत्पूर्वगीर्वाणगर्वम् कुर्वाणः साम्परायं रथचरणपतिः स्तेयसीं वः प्रशस्तिम् धां दुग्धाभिभासं भयविवशसुनासीरनासीरवर्ती दृह्यद्दोषालिमालिप्रहरणरभसोत्तानि ते वैनतेये विद्रातिद्राक्प्रयुक्तः प्रधनभुवि परावर्तमानेन भर्त्रा निर्जत्य प्रत्यनीकं निरवधिकचरद्धास्तिकास्वीयरध्यम् पद्यं विश्वस्य दास्वान् प्रधयतु भवतो हेतिरिन्द्रानुजस्य नन्दिन्यानन्दशून्ये गलति गणपतव्याकुले बाहुलेये चण्डे चाकीर्त्यकुण्ठे प्रथमपरिषदि प्राप्तवत्यां प्रमादम् उच्छिद्याजौ बलिष्ठं बलिजभुजवनं यो ददावादिभिक्षोः भिक्षां तत्प्राणरूपां स भवदकुशलं कृष्णहेति क्षिणोतु रक्तौघाभ्यक्तमुक्ता फललुलितललद्वीचिवृद्धौ महाब्धौ सन्ध्यासम्बद्धताराजलधरसबलाकाशनीकाशकान्तौ गम्भीरारम्भमम्भश्चरमसुरकुलं वेदविघ्नं विनिघ्नन् निर्विघ्नं वः प्रसूतां व्यपगतविपदं सम्पदं चक्रराजः काशीविप्लोषचैद्यक्षपणधरणिजध्वंससूर्यापिधान ग्राहद्वेधात्वमालित्रुटनमुखकदा वस्तु सत्कीर्तिगाधाः गीयन्ते किन्नरीभिः कनकगिरिगुहागेहिनीभिर्यदीयाः देयाद्दैतेयवैरी ससकलभुवनश्लाघनीयां श्रियं वः नानावर्णान् विवृण्वन् विरचितभुवनानुग्रहान् विग्रहान्यः चक्रेष्वष्टासु मृष्टासुरवरतरुणी कण्ठकस्तूरिकेषु आतारादर्णमालावधिषु वसति यः पूरुषो वः सवध्यात् यद्वैरुद्धूतसत्त्वैरुपहितमबहिर्ध्वान्तमध्वान्तवर्ती